गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परा भद्रं कर्णेऽपि शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यचत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितयतायुः सुस्ति न इन्द्रो वृद्धश्रवाः सुस्ति नः पूषा विश्ववेताः सुस्ति नस्तार्क्ष्यो हरिष्टनेमिः सुस्ति नो बृहस्पतिर्दधातु ॐ शां धिष्ं शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्लितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृदं वच्मि सत्यं वच्मि अवत्तु माम् अववत्तारम् अवस्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अव पश्चात्ता आद अवपुरस्ता आद आद् आद आद् अवदक्षिणात्ता आद् अव चोर्धा अवाधरात्ता आद, अवा आद।, अवा आद। सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसि सर्वं जगति तं त्यक्तो जायते सर्वं जगति तं त्वत्तस्तिष्ठति सर्वं जगति तं त्वयि लयमेष्यति सर्वं जगति तं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नपः त्वं चत्वारि वा आत्पदानि त्वं गुणत्रयातीतः त्वमवस्था अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्भुवस्वरूपम् गृणादि ईं पूर्वमुच्चार्यवर्णादि ईंस्तदनन्तरम् अनुस्वारः परतरः अर्धे एुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं व्यकारः पो ऊर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपम् बिन्दुरुत्तररूपं नादः सन्धानं सगृहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निजृगाय त्रीच्छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदया एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रतं च वरतं हस्तेर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूचितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते एतत्पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलं गोतरायैकदन्ताय विघ्ननाशिने शिवसुताय वरतमूर्तये नमः एतदधर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैकीर्न बाध्यते स सर्वत्र सुखमेधते स नोतिव पापं प्रातरति यानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्रातियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इतमथर्वशीर्षमशिष्यायनधेयं यो यति मोहादास्यति स पापी भवति सहस्रावर्तनाद्यञ्यङ्कामधीते तं तमनेन साधयेद् अनेन, अनेन गणपतिमपि शिञ्चति स वाक्मी भवति चतुर्थ्यामनश्नन् जपति स विद्यावान् भवति इत्यतर्वणवाक्यं ब्रह्माध्यावरणं विद्याद् न पिपेति यो दूर्वाङ्गुरैर्यचति स वैश्रवणोपमो भवति यो लाचैर्यचति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साजसमिद्भिर्यचति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चसि भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा सिद्धमन्द्रो भवति महाविघ्ना आत्प्रमुच्यते महादोषा आत्प्रमुच्यते महाप्रत्यवाया आत्ममुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं भेदा इत्युपनिषत् ॐ शान्ति शान्ति शान्तिः ॐ भद्रङ्कर्णेऽपि शृणुयाम देवाः भद्रं पश्ये माक्षदुर्यचत्राः धीरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः व्यशेमदेवहितयदायुः सुस्ति न इन्द्रो वृद्धस्रवाः सुस्ति नः पूषा विश्ववेदाः सुस्ति नस्तार्क्ष्यो अरिष्टनेमिः सुस्ति नो बृहस्पतिर्दधातु शां धि्यां दीशां देहे ॐ यदक्षरपथभ्रष्टं मात्राहीनं हीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसितपरमेश्वर विसर्गबिन्दुमात्राणि पथपाताक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष महेश्वर